ओम श्री परमात्मने नमः अथ द्वादशो ध्यायः भक्ति योगः अर्जुन उवाच एवं सततयुक्ताये युक्ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः श्रीभगवानुवाच मय्या ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः ये त्वक् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यम् च कूटस्थमचलन्ध्रुवम् सन्नियम् येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते क्लेशोधिकतरस्तेषा अव्यक्तासक्तचेत अव्यक्ता, अव्यक्ता हि गतिर्दुख देहवद्भिर्वाप्यते ये तु सर्वाणि कर्माणि मयि संन्यस्य मत्पराः अनन्येनैव योगेन मान्ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात्पार्थ मय्यावेशितचेतसाम् मय्येव मन आधस्त्व मयि बुद्धिन्निवेशय निवसिष्यसि मयि एव अथ ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन्सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमश्रिमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानौ विशिष्यते कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समधु दुख सुख हक्षमी संतुष्ट योगी यतात्मा दृढ़ निश्चय मय्यर्पित मनो बुद्धि यो मद्भक्त मे प्रिय यस्मानो द्विजते लोकः लोकानो द्विजते चयः हर्षमर्श हर्षामर्श भयो दुएगई ही मुक्तो यस सच में प्रिया आनपेक्ष तुच्छ दक्षा यो मत भक्तस यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यस्त मे प्रियः समशत्रौ च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु ङ्गविवर्जितः तुल्यन् तुल्यन् इन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान्मे प्रियो नरः ये तु यथोक्तं पर्युपासते व्रद्ध धाना मत परमाह भक्तास्ते तीवमे प्रियाह ओन् तत्सदिति श्रीमद् भगवद्गीतासु उपनिषदसु ब्रह्म विद्यायाय योग भक्ति नाम द्वादशोऽध्यायः यू भगिनी